श्री पितृगाथा स्तोत्र इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयाद् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयाद् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयाद् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयाद्
एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भविष्यति विष्णावसतचित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भविष्यति विष्णावसतचित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भविष्यति विष्णावसतचित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भविष्यति विष्णावसतचित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः
अपिनः संततो जातो ध्वजं केशव मंदिरे दास्यते देव देवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयाद् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देव देवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयाद् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देव देवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयाद् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देव देवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयाद् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो
भविष्यति शुचिव्रतः अपिनः संततौ जायेत विष्णवालय विलेपनः सम्मार्जनम् वधरमात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधरमात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधरमात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधरमात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः
उरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा
पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णुवालय विलेपनः सम्मार्जनम् वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णुवालय विलेपनः सम्मार्जनम् वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णुवालय विलेपनः सम्मार्जनम् वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णुवालय विलेपनः सम्मार्जनम् वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन
अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भविष्यति विष्णावसतचित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भविष्यति विष्णावसतचित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भविष्यति विष्णावसतचित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनं वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भविष्यति विष्णावसतचित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनं वधर्मात्मा
करिष्यति च भक्तितः अपिनः संततो जातो ध्वजं केशव मंदिरे दास्यते देव देवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देव देवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देव देवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देव देवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति
हरि मंदिर कर्तायो भविष्यति शुचिव्रतः अपि नः संततौ जायेत विष्णवालय विलेपनः सम्मार्जनम वधरमात्मा करिष्यति च भक्तितः अपि नः संततौ जातो ध्वजं केशव मंदिरे दास्यते देव देवाय दीपं पुष्पानुलेपन अपि नः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भविष्यति विष्णावसतचित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपि नः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधरमात्मा करिष्यति च भक्तितः अपि नः संततौ जातो ध्वजं केशव मंदिरे दास्यते देव देवाय दीपं पुष्पानुलेपन अपि नः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भविष्यति विष्णावसतचित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपि नः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधरमात्मा करिष्यति च भक्तितः अपि नः संततौ जातो ध्वजं केशव मंदिरे दास्यते देव देवाय दीपं पुष्पानुलेपन अपि नः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भविष्यति विष्णावसतचित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपि नः स्वकुले कश्चिद् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधरमात्मा करिष्यति च भक्तितः अपि नः संततौ जातो ध्वजं केशव मंदिरे दास्यते देव देवाय दीपं पुष्पानुलेपन अपि नः स्वकुले भूयात् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भविष्यति विष्णावसतचित्रकृत इमाश्च पितरो देवा
गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयाद् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयाद् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयाद् एकादश्यां हियो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्यति विष्णावसत चित्रकृत इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदु सिंहस्य यमोघस्य तपस्विनः अपिनः स्वकुले कश्चिद् विष्णु भक्तो भविष्यति हरिमंदिर कर्तायो भविष्यति शुचिव्रतः अपिनः संततौ जायेत् विष्णवालय विलेपनः सम्मार्जनम् वधर्मात्मा करिष्यति च भक्तितः अपिनः संततौ जातो ध्वजं केशव मंदिरे दास्यते देवदेवाय दीपं पुष्पानुलेपन अपिनः स्वकुले भूयाद् एकादश्यां हियो नरः करिष्यति उपवासं च
सर्वपातक हानिदं महापातक युक्तो वा पातकी चोपपातकी विमुक्त पापो भविष्ति विष्णावसत चित्रकृत।